नीराजनावृणीमहे गातो यज्ञाय आगातो यज्ञपतये दैवी यदुस्तस्मात् अजायत तस्मादश्वा अजायन्त ये केचो मया ददः गावो भजग्निरे तस्मात् ज्ञाता अजावयः यत्पुरीत् बाहुराजन्यकृतः पूरो तदस्य यद्वैश्यः पद्माकुं सूत्रो अजायत चन्द्रमा मनसोऽजातो चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आदिदन्तरिक्षगो विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयिदं तदेवाः तानि कर्माणि पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे ऋचं ब्राह्म्यमादमन्ना ध्यायादरे आयङ्गो पृष्टिरक्रमीदसनन्मातरं पुनः पितरं च प्रयन् सुवः त्रिगो श्रद्धामविराजतेषु यज्ञशः दैवो यो मानुषो गन्धः समाधि जन्मस्वरविर्युदा दिव्यश्रीचन्दनस्नानं समर्पयामि धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धराः प्रचोदयात् शृण्वन्ति स्वनाममृतस्य गोपान् पुण्यामस्या उपशुद्धो विवाचो महीं दिव पृथिवीमन्तरिक्षं तच्छ्रोणैतिष्ठव इच्छमानाः पुण्यं तु श्लोकं यजमानाय कृण्वति स्योना पृथिवी भवानुक्षरा निवेशनी यच्चानुशर्म सत्प्रदाः अतिथिर्देवा गन्धर्वाः मनुष्याः पितरा सुरास्तेषां सर्वभूतानां माता मेदिनी महतामही सावित्री गायत्री जगत्युर्वी पृथिवी बहुला विश्वा भूता कथमाकाया सा सत्येति अमृतेति वसिष्ठः इक्षुशालीयवसस्य बलाढ्ये पारिजाततरुशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गपयोधरान्वितां इन्दीवराक्षीं नवशालिमञ्जरीं शुकं दधानं शरणं भजामहे सप्तविवतितगुणा पुरन्तो यत्र धीरा मनसा वाच भद्रता सखाय सख्यानि जानते भद्रैष्यां लक्ष्मीर्निहितादिवाची ॐ शान्ति शान्ति शान्तिः श्री लक्ष्मी वेंकटेश्वर स्वामी देवताभ्यो नमः इति गन्धादिपर्वतस्नानानन्तरम् इति कुङ्कुमाभिलेपन स्नानं कैलासवासिनी देवी कस्तूरी तिलकोदरी कालिनी गिरिजाम्बोरी कुङ्कुमामात्रकाचयतु कुङ्कुमाभिलेपन स्नानं समर्पयामि आयने ते परायणे दूर्वारोहन्तु विष्णुनीः शराश्च पुण्डरीकानि समुद्रस्य गृहायिमे ॐ भद्रं करणे विष्णुयामदेवाः इति गन्धादिपर्वतस्नानानन्तरम् इति कुङ्कुमाभिलेपन स्नानं कैलासवासिनी देवी कस्तूरी तिलकोदरी लक्ष्मी रमण गोविंद नारायणं देवमक्षरं परमं पदम्
विश्वभुवतीवती पतिं विश्वस्याश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं नारायणं नारायणपरो ज्योति గోవింద గోవింద గోవిందా